योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। परमं कुर्वन्तु। ह्यः किं चिन्तितम् अस्माभिः इति चेत् अग्ने इन्द्र इत्यादौ यत्र अवयवकार्यमपि प्राप्नोति समुदायकार्यमपि प्राप्नोति तत्र अन्तरङ्गत्वात् अवयवकार्यमेव स्यात् न तु समुदायकार्यं। तथा सति समुदायकार्यं यत् तस्य अनवकाशत्वं स्यात् इति आक्षेपे कृते तत्र समाधानमुक्तं नास्ति। अग्ने आयाहि इत्यादिषु समुदायकार्यस्य अवकाशत्वं वर्तते। कथमिति चेत् येन नाप्राप्ति अथवा तु मध्यपवादन्यायेन तत्र अयादेशः एव प्राप्नोति न तु यण् इति चिन्तनं कृतं। ततः अग्रे दधीन्द्रे तत्र यथा दधि शब्दस्थ इकारः समादीर्घत्वं प्राप्नोति तथैव एकारे विद्यमानस्य इकारस्यापि स्यात् इति आक्षेपे कृते तत्रापि समाधानं दत्तं नास्ति। तत्र ए ओङ् ऐ औच् इत्यादि सन्धिवर्णेषु अर्थात् समुदाये अवयवानां प्राधान्येन निर्देशः नास्ति इति कृत्वा तन्निमित्तीकृत्य यत् कार्यं विहितं तद् न प्राप्नोति इत्यपि चिन्तनं कृतम्। एवं ग्रहणपक्षः चिन्तितः। इतः परम् अग्रहणपक्ष आशङ्काबीजं किम् इति वदन्ति। तत्र तैः किम् उच्यते इति चेत् अवयवाः ये सन्ति ते अवयवाः अत्र किमपि प्रष्टव्यं नास्ति खलु, अग्रे गन्तुं शक्यते खलु। तर्हि अत्र इदानीं किम् उच्यते इत्युक्ते समुदाये ये अवयवाः सन्ति एकार ओकारादिषु ये अकार इकार अथवा तु अकार उकारादि अवयवाः सन्ति ते तिरोहिताः अन्तर्भूताः, ते न पृथक्त्वेन उपलभ्यन्ते। तर्हि अवयवानां समुदाये तिरोहितत्वात् तेषां किं नास्ति, स्वातन्त्र्यं नास्ति, ते परतन्त्राः यतः ते पृथक्त्वेन न उपलभ्यन्ते इति कृत्वा। तर्हि तेषां पारतन्त्र्यात् स्वातन्त्र्याभावात् प्रधानं निमित्तीकृत्य यत् कार्यं विहितं तत् कार्यं न प्राप्नोति इति अग्रहणपक्षे चिन्तनं क्रियते। यथा पश्यन्तु एकवारं पङ्क्तिं पठामि। इदानीम् अग्रहणपक्ष आशङ्काबीजम् उपन्यस्यते। अभ्यन्तरश्च इति तिरोहितत्वात् अवयवानां समुदायकार्ये च पारतन्त्र्यात् स्वकार्यस्य अप्रयोजकत्वात् नरसिंहवत् जात्यन्तरयोगात् वर्णान्तर सारूप्यं सारूप्यं मात्रेण तत्कार्य अप्रवर्तनादित्यर्थः। स्वकार्यस्य अप्रयोजकत्वात् इति उक्तं। स्व इत्यनेन किं स्वीकर्तव्यं प्रकृते इति चेत् स्वकार्यम् इत्यनेन किम् अवयवकार्यम् अकस्वर्णे दीर्घः इत्यादि कार्यं स्वीकर्तव्यं। तर्हि स्वकार्यस्य अप्रयोजकत्वात् अकस्वर्णे दीर्घः इत्यादि कार्यस्य अप्रयोजकत्वं प्रकृते उच्यमानं वर्तते। तत्र पश्यन्तु किं वदन्ति अग्रे, नरसिंहवत् जात्यन्तरयोगात्। नरसिंहे नरत्वम् इति जाति वर्तते वा? आम् अस्ति वा? अस्ति खलु। अस्ति खलु। नरत्वमस्ति वा सिंहत्वमस्ति वा, किं वक्तुं शक्यते? सिंहत्वमस्ति, द्वयमपि। नरसिंहे द्वयमपि अस्ति। नरत्वं वस्तुतः इति नरत्वम् इति वक्तुं न शक्नुमः, यतः सिंहत्वमपि अस्ति खलु। तर्हि सः नरः एव न। एक एव जाति तर्हि नरसिंहे किम् एका एव जाति तर्हि सिंहत्व। नरसिंह वस्तुतः नरसिंहे नरत्वं नास्ति, द्वयमपि अस्ति खलु। तर्हि नरसिंहे यथा नरत्वं नास्ति तद्वदत्र प्रकृतेऽपि समुदाये विद्यमानः यः आकारः, एकाये विद्यमानः यः आकारः तत्र अत्वं नास्ति। किमर्थं? तत्र केवलम् अकारमात्रं न खलु समुदाये, इकारोऽपि वर्तते। तर्हि नरसिंहवत् जात्यन्तरयोगात्
वर्णान्तरसारूप्यमात्रेण किमस्ति प्रधानः अ इ उण् इत्यत्र यः पठितः अकारः तद् सारूप्यं वर्तते एकारस्थे अकारे अपि, परन्तु तावता सारूप्यमात्रेण प्रधाने यत् कार्यं विहितं तदत्र न प्राप्नोति इत्यर्थः। सारूप्यमात्रेण अकसवर्णे दीर्घः इत्यादि कार्यं न प्रवर्तते इति अग्रहणपक्षः चिन्त्यते। अवगतं वा? आम् आचार्य, किन्तु सारूप्यमात्रेण इत्युक्ते किम्? अ इ उण् इत्यत्र यः अकारः पठितः प्रधानः अकारः तस्य अकारस्य यत् स्वरूपं तदेव अत्र समुदाये एकारे पठितः यः अकारः वर्तते तस्यापि अस्ति। सारूप्यं नाम समानं रूपम् इत्यर्थः। आम् आम् अवगतम्। तर्हि समानं रूपमस्ति इति कृत्वा अ इ उण् इत्यत्र अकारस्य यत् कार्यं भवति तद् अत्र समुदाये विद्यमाने अकारे न भवति। किमर्थं? केवलं सारूप्यं तावदेव वर्तते, न तावता तत्र विद्यमानम् अत्वम् अत्र नास्ति इति कृत्वा कार्यं न भवति। अवगतम्? आम् आचार्य, स्पष्टमस्ति। हि अयम् अग्रहणपक्षः उच्यते। एवं पक्षद्वयं, ग्रहणपक्षः अग्रहणपक्षः इति। इतः परम् अग्रे यदि वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते इति उच्यते तर्हि केचन दोषाः सम्भवन्ति इति दोषाः प्रदर्श्यन्ते। यदि वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते इति उच्यते तर्हि दोषाः सम्भवन्ति। के दोषाः इति प्रथमः दोषः तत्र उच्यते वर्णैकदेशाः वर्णग्रहणेन चेत् सन्धि अक्षरे समानाक्षर विधिप्रतिषेधः इति वार्तिकम् उच्यते। किं? वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते यदि तर्हि सन्धि अक्षरे समानाक्षर विधिप्रतिषेधः वक्तव्यः भवति। अर्थात् सन्धि अक्षरे एकारे अकार इकारौ स्तः तर्हि एकारेण अकार इकारयोरपि ग्रहणं भवति इति यदि उच्यते तर्हि समानाक्षर विधि प्राप्नोति। प्रधानम् अ इ उण् इत्यादि विद्यमानम् अकारम् इकारं निमित्तीकृत्य यत् कार्यं विहितं तत् कार्यम् एकारस्थे अपि प्राप्नोति, अतः तस्य प्रतिषेधः वक्तव्यः भवति इति दोषः। अवगतं वा? आम् आचार्य। अस्तु, इतः अग्रे पङ्क्तिं पठन्ति वा? वर्णैकदेशाः वर्णग्रहणेन चेत् सन्ध्यक्षरे समानाक्षर आश्रयः विधिः प्राप्नोति सः प्रतिषेध्यः। अग्ने इन्द्रं वायु उदकम् अकस्सवर्णे दीर्घः इति दीर्घत्वं प्राप्नोति। सम्यक् वा? यदि वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते इति उच्यते अर्थात् एकार ओकारेण अकार इकार उत अकार उकारयोः ग्रहणं भवति इति यदि वदामः तर्हि दोषः। कथं? तर्हि तत्र किं भवति इत्युक्ते प्रधानम् अकारम् इकारम् अथवा तु उकारं निमित्तीकृत्य यत् कार्यं विहितं तदत्रापि स्यात्, अतः तस्य निषेधः वक्तव्यः भवति इति उच्यते। यथा अग्ने इन्द्रम् इति वर्तते। अग्ने इन्द्रम् इत्यवस्थायां तत्र एकः विषयः आदौ वक्तव्यः। तत्र समानाक्षर विधिप्रतिषेधः इति अस्ति खलु पदं वार्तिके। तत्र समानाक्षर विधिः इत्यत्र यः समानशब्दः वर्तते तेन समानशब्देन पूर्व व्याकरणवचनं वर्तते यत् दश समानाः इति अस्ति। दश समाना इत्युक्ते समानाः वर्णाः इत्यनेन प्रकृते अ आ इ ई उ उ ऋ ऋ लृ लृ इति दश वर्णाः पठिताः। तत् पठित्वा अग्रे दश समानाः इति पठितम्। तर्हि समानाः इत्यनेन अग्वर्णाः विवक्षिताः सन्ति। समानाक्षर विधिप्रतिषेधः इत्यत्र समानशब्देन अक्वर्णाः विवक्षिताः। पूर्ववैयाकरणानां समानाः इति दश
अग्वर्णानां संज्ञा वर्तते इति कृत्वा तर्हि वर्णेकदेशे सन्ध्यक्षरे समानाक्षरविधिप्रतिषेधः इत्यत्र समानाक्षरविधिः इत्यनेन अग्वर्णविधिः प्राप्नोति इत्याशयः। अतः तस्य प्रतिषेधः वक्तव्यः इति। लकारस्य दीर्घः अस्ति वा? तैः स्वीक्रियते, वस्तुतः एवं। नास्ति। अस्तु पूर्ववैयाकरणैः स्वीक्रियते स्म, परन्तु अस्माभिः न स्वीक्रियते तत्। अस्तु वा? हा, इदानीम् अत्र उदाहरणं यथा अग्रे दोषं दर्शयन्ति, यथा तत्र अग्ने इन्द्रम् इत्यवस्थायां वर्णेकदेशाः वर्णग्रहणेन एकारग्रहणेन तदवयवानाम् अकार इकारयोः अपि ग्रहणं भवति इति कृत्वा अत्र इदानीम् अग्ने इत्यत्र इकारः वर्तते, इन्द्रम् इत्यत्र परे सवर्णः इकारः अस्ति इति कृत्वा अत्र किं स्यात्? सवर्णदीर्घ। अकस्वर्णे दीर्घः इत्यनेन सवर्णदीर्घः स्यात्। एवमेव वायो उदकम् इत्यत्र ओकारेण तदवयवस्य उकारस्य ग्रहणं भवति इति कृत्वा परेऽपि उकारः अस्ति इत्यतः सवर्णदीर्घः स्यात् अत्रापि। अयं दोषः। अतः किं कर्तव्यं स्यात्? तस्य प्रतिषेधः वक्तव्यः स्यात्। सम्यक् वा? इति यदि वर्णेकदेशाः वर्णग्रहणेन गृह्यन्ते इति उच्यते तर्हि अयं दोषः। अतः अस्य प्रतिषेधः वक्तव्यः इति वर्णग्रहणपक्षे एकः दोषः दर्शितः। अहं पुनः एकवारं पङ्क्तिं पठामि। वर्णेकदेशाः वर्णग्रहणेन चेत् सन्ध्यक्षरे समानाक्षर आश्रयः विधिः प्राप्नोति सः प्रतिषेध्यः। यथा अग्ने इन्द्रं वायो उदकम् अकस्वर्णे दीर्घः इति दीर्घत्वं प्राप्नोति। स्पष्टम्? अस्तु, प्रदीपं पठन्ति वा? समानाक्षरेति समानशब्देन निर्देशाद् अकोभिधीयन्ते दश समानाः इति वचनात् तेन समानकार्यं प्राप्नोति इत्यर्थः। स्पष्टमस्ति? समानाक्षरे इति समानशब्देन पूर्व आचार्य निर्देशात् अक्वर्णाः अभिधीयन्ते, अकः अभिधीयन्ते, दश समानाः इति वचनं तत्र उक्तमस्ति इति कृत्वा तत्र उद्योते दत्तमस्ति, पश्यन्तु अधः वचनादिति अ आ इ ई उ ऊ ऋ ऋ लु लु दश समानाः इति पूर्वव्याकरणवचनादित्यर्थः। सम्यक्? तेन समानकार्यं प्राप्नोति। समानकार्यम् इत्यनेन अग्रूप समान अक्षरकार्यं प्राप्नोति इत्यर्थः तत्र स्वीकर्तव्यः। तस्य प्रतिषेधः वक्तव्यः भवति इति तत्र समन्वयः कर्तव्यः। सम्यक्? अग्रे पठन्ति वा? तर्हि अयं प्रथमः दोषः। यदि वर्णेकदेशाः वर्णग्रहणेन गृह्यन्ते इति उच्यते तर्हि अयमेकः दोषः भवति। इतोपि एकः दोषः उच्यते अग्रे द्वितीयं वार्तिकं। पठन्तु। दीर्घे ह्रस्वविधि प्रतिषेधः। दीर्घे ह्रस्वाक्षराश्रयः विधिः प्राप्नोति स प्रतिषेध्यः। आलूय प्रलूय ह्रस्वस्य पितिकृति तुग् भवति इति तुक् प्राप्नोति। इदानीं यदि वर्णेकदेशाः वर्णग्रहणेन गृह्यन्ते इति उच्यते तर्हि दीर्घे एकार ओकारे ह्रस्वं निमित्तीकृत्य यत् कार्यं विहितं तदपि प्राप्नोति। यतः एकारे उकारोऽपि वर्तते, इकारोऽपि क्षम्यताम्, एकारे इकारः वर्तते, ओकारे उकारः वर्तते, ह्रस्वः वर्णः। सम्यक् वा? तर्हि एकारेण इकार उकारयोः ग्रहणं भवति इति कृत्वा ह्रस्वं निमित्तीकृत्य यत् कार्यम् उच्यते तत् कार्यम् एकार ओकारे अपि स्यात्। अतः तस्य प्रतिषेधः वक्तव्यः इति वार्तिकस्य अर्थः। दीर्घे एकारः ओकारः दीर्घः, तत्र दीर्घे ह्रस्वविधिः प्राप्नोति, यत् अर्थात् इकारम् उकारं निमित्तीकृत्य यत् कार्यं वक्तव्यं तत् तत्रापि स्यात्। अतः तस्य प्रतिषेधः वक्तव्यः भवति इति
द्वितीयः दोषः। दीर्घे ह्रस्वाक्षराश्रयः विधिः प्राप्नोति सः प्रतिषेध्यः। यथा आलूय प्रलूय। आलूय आङ्गुपसर्गपूर्वक लुञ् छेदने इति धातोः क्त्वा प्रत्यये किं भवति? समासे क्त्वा समासे नञपूर्वे क्त्वोल्यप इत्यनेन सूत्रेण क्त्वा इत्यस्य स्थाने ल्यबादेशे आलूय इति रूपं सिद्ध्यति। एवमेव प्रौपसर्गपूर्वक लुञ् छेदने इति धातोः क्त्वा प्रत्यये क्त्वः स्थाने ल्यबादेशे प्रलूय इति रूपं सिद्ध्यति। सम्यक् वा? पश्यन्तु, अत्र इदानीम् ऊकारः दीर्घः अस्ति, परन्तु दीर्घे ह्रस्वोकारद्वयमस्ति। ह्रस्वोकारद्वयोः मेलनेन खलु दीर्घः सिद्ध्यति। तर्हि अत्र प्रकृते इदानीं ह्रस्वः वर्तते इति कृत्वा तं ह्रस्वं निमित्तीकृत्य ह्रस्वस्य पिति कृति तुक् इत्यनेन सूत्रेण तुगागमः स्यात्। एवमेव प्रलुय इत्यत्रापि समानम्, उभयत्रापि समानं तुगागमः प्राप्नोति। अतः परन्तु तुगागमे कृते अत्र प्रलूय आलूय इति रूपं न स्यात्। अतः किं कर्तव्यं? तस्य प्रतिषेधः वक्तव्यः भवति इति वर्णेकदेशाः गृह्यन्ते चेत् द्वितीयः दोषः। पंक्तिं पठामि, पश्यन्तु। दीर्घे ह्रस्व इति प्रतिषेधः। दीर्घे ह्रस्वाक्षर आश्रयः विधिः प्राप्नोति सः प्रतिषेध्यः। आलूय प्रलूय ह्रस्वस्य पिति कृति तुक् भवति इति तुक् प्राप्नोति, अतः तस्य प्रतिषेधः वक्तव्यः भवति इत्याशयः। अग्रे आक्षेपबाधकभाष्यं। नैष दोषः आचार्यप्रवृत्तिर्ज्ञापयति न दीर्घे ह्रस्वाश्रयः विधिर्भवति इति। यदयं दीर्घाच्छेत्तुकं शास्ति। इदानीं किम् उच्यते अत्र इति चेत् भवद्भिः किम् उक्तम्? ऊकारे ह्रस्वोऽपि उकारः वर्तते इति कृत्वा तं ह्रस्वं निमित्तीकृत्य अत्र ऋगागमः प्राप्नोति, अतः तस्य प्रतिषेधः वक्तव्यः इति ग्रहणपक्षे दोषः भवति इति खलु भवन्तः वदन्ति। परन्तु नास्ति, अयं दोषः अत्र न भवति इति तैः आक्षेपबाधकभाष्यम् उच्यते। किमर्थं दोषः न अत्र इति चेत् अत्र आचार्यैः अग्रे इतोपि एकं सूत्रम् उच्यते। किं सूत्रम् इति चेत् छे च इति एकं सूत्रमस्ति। दीर्घे ह्रस्वनिमित्तकं कार्यं न भवति इति आचार्याणां सूत्रमेव एकं ज्ञापयति इति ज्ञापकं वदन्ति। इतः परं किं ज्ञापकं? दीर्घे ह्रस्वं निमित्तीकृत्य कार्यं न प्राप्नोति इति आचार्याणाम् एकं सूत्रं तत्र ज्ञापकं भवति इति उच्यते। किं सूत्रं ज्ञापकम् इति चेत् तत्र छे च इति सूत्रं वर्तते। ज्ञायते खलु इदं सूत्रम्? आम्, छे परे ह्रस्वस्य तुगागमः विधीयते। आम्, सम्यक् वा? पश्यन्तु, तत्र यथा शिवच्छाया इति अस्ति उदाहरणं। शिवच्छाया इति उदाहरणं वक्तुं शक्यते। शिवछाया इति स्थिते छे परे शिव इति अकारः ह्रस्वः अस्ति इति कृत्वा तस्य ह्रस्वस्य अकारस्य तुगागमे शिवच्छाया इति रूपं सिद्ध्यति। तकारस्य चकारादेशे कृते किं भवति? शिवच्छाया इति रूपं सिद्ध्यति। सम्यक् वा? पश्यन्तु, छे च इति सूत्रं पठित्वा ततः अग्रे दीर्घादपि किं? दीर्घात् इति सूत्रं पठितम्। छे च इति सूत्रानन्तरम् अग्रे दीर्घात् इति सूत्रं पठ्यते पाणिनिना। तर्हि पश्यन्तु, यदि दीर्घे विद्यमानः यः ह्रस्वः दीर्घे विद्यमानः यः ह्रस्वः तं निमित्तीकृत्य यदि तुगागमः स्यात् तर्हि दीर्घादिति सूत्रं किमर्थम् अपेक्षितम्?
दीर्घे उकारेऽपि ह्रस्वः उकारः वर्तते इति कृत्वा तं निमित्तीकृत्य तत्र तुगागमः सिद्ध्यति स्म खलु। पुनः किमर्थं दीर्घात् इति सूत्रं कुतः कर्तव्यं? दीर्घादपि तुगागमः भवति इति किमर्थं वक्तव्यम्? ज्ञापयति खलु दीर्घात् इति सूत्रं स्वयं ज्ञापयति इदानीं। किं ज्ञापयति तर्हि इति चेत् दीर्घे ह्रस्वं निमित्तीकृत्य कार्यं किञ्चित् न भवति इति ज्ञापयति। दीर्घात् इत्यस्य उदाहरणं किं वक्तुं शक्यते? छे छिद्यति अथवा क्षम्यतां छे छिद्यते। छे इति एकारः दीर्घः, परे छिद्यते इति छकारः वर्तते, तर्हि दीर्घात् तुगागमः अत्र कृतः छे छिद्यते इत्यत्र। सम्यक् वा? अत्रापि वस्तुतः यदि दीर्घे विद्यमानः यः ह्रस्वः तं निमित्तीकृत्य यदि कार्यं प्रवर्तते तर्हि अत्रापि प्रकृते छे छिद्यते इत्यत्रापि किं दीर्घादिति सूत्रं नापेक्षितम्। तत्रापि ह्रस्वमेव निमित्तीकृत्य छे च इत्यनेनैव किं कर्तुं शक्यते स्म? तुगागमः कर्तुं शक्यते स्म। सम्यक् वा? परन्तु तत् कार्यं तत्र न कृतम्, अपि तु आचार्यैः पृथगेव एकं सूत्रं पुनः कृतं दीर्घादिति। तर्हि यदि दीर्घे विद्यमानं ह्रस्वमिति कृत्य कार्यं क्रियते तर्हि दीर्घादिति सूत्रं व्यर्थं स्यात्। व्यर्थं सत् किं ज्ञापयति? दीर्घे ह्रस्वं निमित्तीकृत्य कार्यं न प्रवर्तते इति ज्ञापयति। सम्यक् वा? आमाचार्य। तर्हि नेषदोषः आचार्यप्रवृत्तिर्ज्ञापयति न दीर्घे ह्रस्वाश्रयः विधिः भवति इति। यदयं दीर्घात् छेतुकं शास्ति, दीर्घात् छे परे तुक् विधानं यत् करोति आचार्यः तद् ज्ञापकं भवति इत्याशयः। अग्रे आक्षेप साधकभाष्यम् नैतदस्ति ज्ञापकम् अस्ति हि अन्यदेतस्य वचने प्रयोजनं किं पदान्ताद्वा इति भाषां विभाषां वक्ष्यामिति। इदानीम् अस्माभिः तर्हि दीर्घात् च इति सूत्रं यदस्ति तद् ज्ञापकम् इति उक्तं, परन्तु इदानीं किम् उच्यमानम् इत्युक्ते दीर्घात् च इति सूत्रम् अत्र ज्ञापकं भवितुं नार्हति इति उच्यते। किमर्थं दीर्घात् च इति सूत्रं ज्ञापकं न भवति इति चेत् दीर्घात् च इति सूत्रस्य अन्यत् किञ्चित् प्रयोजनमस्ति। किं प्रयोजनम् इत्युक्ते दीर्घात् च इति सूत्रानन्तरम् अग्रे पदान्ताद्वा इति एकं सूत्रं पठ्यते। सम्यक् वा? दीर्घात् च इति सूत्रानन्तरम् अग्रे पदान्ताद्वा इति सूत्रं वर्तते। तत्र पदान्ताद्वा इति सूत्रं प्रति अनुवृत्त्यर्थं किं कृतमस्ति? दीर्घात् च इति सूत्रं पठितम्। दीर्घात् पदान्तात् छे परे तुगागमः विकल्पेन भवति इति विकल्पार्थम् इदं सूत्रम् उच्यमानमस्ति, न तु दीर्घे ह्रस्वं निमित्तीकृत्य कार्यं न प्राप्नोति। तत्र ज्ञापकं न इदं सूत्रं। तर्हि किमर्थम् इति चेत् दीर्घात् पदान्तात् विकल्पेन तुगागमः भवति इति विकल्पार्थमिदम् उच्यमानम्। तस्मात् तत् सूत्रं न व्यर्थं न च ज्ञापकमपि भवितुं नार्हति इत्यतः अत्र भवद्भिः यदिदानीं ज्ञापकं दर्शितं तद् भवितुं नार्हति इति आक्षेपसाधकभाष्यं पठ्यते। सम्यक् वा? यदि तत्र पश्यन्तु पदान्ताद्वा इति केवलं सूत्रमस्ति इदानीम् इति चिन्तयन्तु। दीर्घादिति नास्ति, अनुवृत्तिः। अस्तु वा? पदान्ताद्वा इति केवलं स्यात् यदि सूत्रं, तर्हि कुड्यच्छाया, अत्र कुड्य इति वस्तुतः किं नास्ति? दीर्घः नास्ति, सत्यं खलु? कुड्य इति वर्तते, दीर्घः नास्ति। यदि दीर्घात् इति सूत्रं पदान्ताद्वा इति सूत्रं प्रति न अनुवर्तेत तर्हि
तत्र कुत्र कुडियच्छाया इत्यादावपि किं स्यात् विकल्पः स्यात्, परन्तु तत्र विकल्पः न इष्टः, अर्थात् ह्रस्वादपि विकल्पः स्यात्, परन्तु विकल्पस्तावत् केवलं दीर्घात् विवक्षितः इति कृत्वा अत्र किं क्रियते, पदान्ताद्वा इति सूत्रं प्रति अनुवृत्त्यर्थं दीर्घाच् इति सूत्रम् अपेक्षितम्, अतः दीर्घाच् इति सूत्रं पठितं, तस्मात् तद् न ज्ञापकम् इति इदानीम् एतैः ज्ञापितम्। सम्यक्? आचार्य। अस्तु, अद्य एतावत् भवतु। इतोपि अग्रे गम्यते चेत् अधिकं भवति। एतावत् एकवारं चिन्तयित्वा श्वः आगच्छामः, अग्रिमं श्वः अनुवर्तयामः। अत्र किमपि प्रश्नः अस्ति चेत् प्रष्टुं शक्यते, नास्ति चेत् समापयामः। एकः प्रश्नः, तत्र दीर्घात् पुनः पदान्तात् वा इति सूत्रद्वयम् अस्ति इति कृत्वा दीर्घात् विषये ज्ञापकत्वं चिन्त्यते। यदि भगवता पाणिनिना तत् मिलित्वा नाम दीर्घात् पदान्तात् वा इति एकं सूत्रं पठ्यते, तर्हि प्रायशः तदा यदि एकमेव सूत्रं पठ्यते तर्हि ज्ञापकत्वं दर्शयितुं न शक्नुमः खलु। तत्र ज्ञापकत्वम् एव न अपेक्षते किल, ज्ञापकत्वम् अपेक्षितमस्ति। दीर्घात् इत्यत्र ज्ञापकत्वम् अपेक्षते। यदि ज्ञापकत्वं न स्यात्, यदि ज्ञापकत्वं न स्यात् तर्हि दीर्घेऽपि ह्रस्वाश्रितः ह्रस्वं निमित्तीकृत्य किञ्चित् कार्यं प्राप्नोति इति दोषः दर्शितः खलु। भवद्भिः इदानीं यदुक्तं, एकमेव सूत्रं कर्तुं शक्यते इति यदुक्तं तदेव अग्रे इतः परं चिन्तनमस्ति। अस्तु वा, श्वः तदेव चिन्तनं क्रियते। एकमेव सूत्रं कर्तुं शक्यते स्म, दीर्घात् पदान्ताद्वा इत्येव पठामः। तदेव अग्रे श्वः चिन्तनं क्रियते। आचार्ये, दीर्घात् इति सूत्रे पदस्य अपेक्षा अस्ति वा? दीर्घात् इति सूत्रे पदस्य अपेक्षा अस्ति वा? पदस्य इत्युक्ते पदस्य अधिकारः आवश्यकमस्ति वा? पदान्ते भवेत् वा इति मम प्रश्नः। न दीर्घात् इति सूत्रं प्रति किं सत्यं पदान्ते एव खलु, पदान्ते एव खलु, पदं तु दीर्घः सत्यं अपेक्षितमेव। सत्यं पदान्ते एव खलु दीर्घः भवेत्। आमां, पदान्ते एव दीर्घः भवेत्। आमां, सत्यमाचार्य, आम्, पदान्ते एव अस्ति। आमां, स्पष्टम्। तत्र वीडियो यदि अद्य लभ्यते, श्रुत्वा तस्य परिशीलनं कर्तुं शक्यते इति चिन्तयामि। प्रेषयामः। अत्र समापयामः। योगेन चित्तस्य पसेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। सर्वेभ्यः धन्यवादाः। धन्यवादः आचार्य, धन्यवादः आचार्य, नमस्कारः आचार्य, शुभदिनम्।